శ్రీమాత్రే నమ పంచశతి ఐదవ శతకం శతకంలోని పదకొండవ శ్లోకం నుండి ఇరవయవ శ్లోకం వరకు వక్శ్రీసరసీజేతరలి భ్రువల్లి కాలిం కాళిం నాదతి జనుషా మాధువ్రతీం వ్యాపృతిం निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाभिभ्रती कामाक्ष्यास्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यम् बाधितबन्धुजीवमधरम् मैत्रीजुषम् पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरः कर्तारमप्याश्रिता या वैमल्यवती सदैव नमताम् चेतः पुनीतेतराम् कामाक्ष्या हृदयम् प्रसादयतु मे सामन्दहास प्रभा दृह्यन्ती तमसे मोहः कुमुदिनी साहाय्यमा बिभ्रती यान्ती चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेङ्खणम् ज्ञानाम्भोनिधिवीचिकाम् सुमनसाम् कोलङ्कषाम् कुर्वती कामाक्ष्यास्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातु कर्दमरुचा। कल्माषताम् बिभ्रती हंसौघैरिव कुर्वती परिचितम् हारिकृतैर्मौक्तिकैः वक्षो जन्म तुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्फुल्लस्तबका इव प्रसृमरा मूर्ताः प्रसाद इव वा इव त्रिपधगा पर्याय इव भ्राजन्ते तव काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना रचना भङ्गी सपत् दायिता कण्ठे बन्धुरदन्तपत्र कुहना व्यापारमुद्रायिता वोष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्खप्रसूनायिता कामाक्षी स्फुरताम् मदीय हृदये त्वन्मन्दहास प्रभा येषाम् बिन्दुरिवो परिप्रचलितो नासाग्रमुक्ता मणिः येषाम् दीन इवाधिकण्ठमयते हारः करालम्बनम् येषाम् ररुणिमा धत्ते स्वयम् रञ्जनम् कामाक्ष्याः प्रभवन्तु ते मम शिवोल्लासायः साङ्कुराः याजाड्याम्बुनिधिम् क्षिणोति भजताम् वैरायते कैरवैः नित्यम् या नियमेन याचयतते कर्तुम् त्रिनेत्रोत्सवम् बिम्बम् चान्द्रमसम् वञ्चयति या गर्वेण सा तादृशी कामाक्षिस्मितमञ्जरी तव कथम् ज्योत्स्नेत्यसौ कीर्त्यते आरुढारभसात् पुरः पुररिपोः आश्लेषणोपक्रमे या ते मातरुपैति ती दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठम् प्रेपयति भ्रुवौ कुटिलयत् रयत्याननम् तां वन्दे मृदुहासपोरसुषमाम् एकाम्रनाथप्रिये वक्त्रेन्दोस्तव चन्द्रिकास्मितरुचिः वल्गु स्फुरन्ती सताम् चकोरमनसाम् कामाक्षि कौतूहलम् एतच्चित्रमहर्निशम् यदधि कामेशम् सदा गाहते बिम्बोष्ठद्युमणिप्रभा च यद्